श्री गुरुचरणम् श्री मार्कण्डेय मुनि विरचित श्री मृत्युंजय स्तोत्रम् रुद्रम् पशुपतिम् स्थाणुम् नीलकंठम् उमापतिम् नमामि शिरसा देवम् किं नो मृत्युः करिष्यति कालकंठम् कालमूर्तिम् कालाग्निम् कालनाशनम् नमामि शिरसा देवम् किं नो मृत्युः करिष्यति नीलकंठम् विरूपाक्षम् निर्मलम् निरुभद्रवम् नमामि शिरसा देवम् किं नो मृत्युः करिष्यति भस्मोद्धूलित सर्वांगम् नागाभरणभूषितम् नमामि शिरसा देवम् किं नो मृत्युः करिष्यति अनन्तम् अव्ययम् शान्तम् अक्षमालाधरम् हरम् नमामि शिरसा देवम् किं नो मृत्युः करिष्यति वामदेवम् महादेवम् लोकनादम् जगद्गुरुम् नमामि शिरसा देवम् किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषपध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति त्रयक्षं चतुर्भुजं शान्तं जटामरुडधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्तं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रणयस्थितिहर्तारं आदिकर्तारं ईश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्तकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति गंगाधरं शशिधरं शंकरं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गाभवर्गदातारं सृष्टिस्थित्यन्धकारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कलभायुर्देहि मे पुण्यं यस्तायुरारोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति शिवेशानं महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नमामि शिरसा देवं किं नो मृत्युः करिष्यति मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति सत्यं सत्यं वदाम्यहं सत्यं सत्यं पुनः सत्यं उद्धृत्य भुजमुच्यते वेदाशास्त्रात् परं नास्ति न तैवं शङ्करात्पदम्।